सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चन तरुणः पत्न्या सह विपणिं गत्वा एकस्याः वृद्धातः एव सर्वदा फलानि स्वीकरोति स्म। तस्याः निर्धनतां ज्ञात्वा साहाय्यार्थं धनं दातुं तेन यदा उद्यतं तदा तया विनयेन तत् निराकृतम्। तस्मात् तेन तरुणेन कश्चन उपायः कृतः। फलानि क्रीत्वा एकं फलं किञ्चित् खादित्वा एतानि फलानि आम्लानि इति वदति स्म। वृद्धा तेन तरुणेन दत्तम् अपरं फलं दन्तैः दृष्ट्वा नैव ननु एतानि मधुराणि सन्ति एव इति यावत् वदेत् तावता सः ततः निर्गच्छति स्म। अतः वृद्धया दष्टं तत् फलम् अनन्यगतिकतया स्वयमेव खादनीयं भवति स्म। प्रतिदिनम् एषा एव घटना आवर्तते स्म। एतद् लक्षितवती तस्य पत्नी पृष्टवती, फलानि मधुराणि एव भवन्ति, तथापि भवान् किमर्थम् असत्यं वदति इति। तदा सः तरुणः अवदत्, तया उत्तमानि फलानि एव विक्रीयन्ते, किन्तु स्वयम् एकमपि न खादति सा। एतेन व्याजेन वा सा फलं खादतु इति उद्देशेन अहम् एवं करोमि इति। एकदा तस्याः वृद्धायाः पार्श्वे उपविष्टा अन्या विक्रेत्री ताम् अपृच्छत्। सः तरुणः ग्राहकः मधुरेषु फलेषु अपि आम्लताम् आरोपयति, तथापि भवती फलतोलनसमये तस्मै एकं फलम् आधिक्येन ददाति, एतत् किमर्थम् इति। मया फलं खादनीयम् इति उद्देशेन सः आत्मना क्रीतम् एकं फलम् आम्लं वदन् मह्यं ददाति इति अहं जानामि। तदहं जानामि इति सः न जानाति, तेन हानिः न प्राप्यते इति धिया अहमपि प्रतिदिनम् एकं फलम् आधिक्येन ददामि तस्मै इति। सः कः इति भवती न जानाति, भवती का इति सः न जानाति। वाणिज्यावसरे एव भवतोः परिचयः, तथापि एषः प्रीतिपूर्णः आदरः उभाभ्यामपि परस्परं दर्शयते यत् तत्तु महते आश्चर्याय इति सस्नेहम् अवदत् सा पार्श्वस्था विक्रेत्री।